ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 32 पाठः गतपाठः प्रवृत्तः। अस्मिन् 32 पाठे तत्र वयं सर्वादौ तावत् लिङ्निमित्ते लृङ्क्रियातिपत्तौ इति सूत्रे तत्र मध्यमपुरुषस्य उत्तमपुरुषस्य च यानि उदाहरणानि भवन्ति। अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम इति अमूषां रूपाणां सिद्धिं कृतवन्तः। तदनन्तरं भूधातोः सकृत् अस्माभिः सर्वाणि अपि रूपाणि पुनरुच्चारितानि। ततश्च उपसर्गाणां सन्दर्भे कश्चन विशेषः तत्र पठितः। तत्र ते प्राग्धातोः इति सूत्रम् अग्रे अस्माभिः पठितं। तस्य अर्थः दृष्टः। ते गत्युपसर्गसंज्ञकाः, गतिसंज्ञकाः उपसर्गसंज्ञकाश्च धातोः प्रागेव प्रयोक्तव्याः इति। ततश्च तत्र आनिलोट् इति सूत्रम् अस्माभिः पठितम्। उपसर्गाणां विषये तु तत्र एषा स्पष्टता प्राप्ता यद्धातोः पूर्वमेव उपसर्गाः प्रयोक्तव्याः गतिसंज्ञकाश्च। प्रादिनां गतिसंज्ञा अपि भवति, उपसर्गसंज्ञा अपि भवति यदि क्रियया योगः भवति तर्हि। ततः तत्र अग्रे आनिलोट् इति सूत्रं पठितं। तस्य अर्थः दृष्टः। उपसर्गस्थात् निमित्तात् परस्य लोडादेशस्य आनि इत्यस्य नस्य णः स्यात्, नकारस्य णत्वं भवति। प्रभवाणि इति च रूपं तत्र सिद्धं भवति। सम्यक्। अत्र भवानि इति रूपं भवति, तत्र भू इति धातुः भवति। भू इति धातोः पूर्वमेव प्र इति उपसर्गः प्रयुज्यते, तस्य प्रयोगो भवति। नायं समासः नाम शास्त्रे विहितः समासः न। अव्ययीभावः तत्पुरुषो वा केवलसमासो वा न। अयं धातोः पूर्वं क्रियमाणः कश्चन प्राक्प्रयोगः, पूर्वं प्रयुज्यते इति प्राक्प्रयोगः। णत्वं विहितं। प्रभवाणि इति रूपं च तत्र अस्माभिः साधितं। ततः अनन्तरं तत्र वार्तिकं पठितं। दुरश्शत्वणत्वयोरुपसर्गत्वप्रतिषेधो वक्तव्यः इति। अस्य अर्थः दृष्टः। यत् दुर् इति यः अस्ति प्रादिः उपसर्गो वा तस्य षत्वे कर्तव्ये णत्वे कर्तव्ये च उपसर्गत्वस्य प्रतिषेधः वक्तव्यः। तस्य फलं तु दुस्थितिः दुर्भवानि इत्यत्र षत्वणत्वयोरभावः। दुस्थितिः इत्यत्र उपसर्गात् सुनोति सुपति इत्यादिना सूत्रेण षत्वं प्राप्तं भवति। दुर्भवानि इत्यत्र आनिलोट् इत्यनेन णत्वं प्राप्तं भवति। उभयत्रापि नाम उभयस्मै अपि सूत्राय उपसर्गात् सुनोति इत्यस्मै वा आनिलोट् इत्यस्मै वा उपसर्गे निमित्तं भवतु इति अपेक्षा भवति। एवञ्च
उपसर्गः अत्र वर्तते नाम दुर्भवानि दुस्थिति इत्यत्र दुस्थिति इत्यत्र षत्वार्थम् उपसर्गे निमित्तं वर्तते, दुर्भवानि इत्यत्र उपसर्गे निमित्तं वर्तते, परन्तु षत्वं णत्वम् अपाकृतं भवतु इत्यर्थम् उपसर्गत्वमेव अपाक्रियते। तस्मात् दुष्स्थितिः दुर्भवानि इत्यादीनि अनिष्टानि रूपाणि न भवन्ति। तद्रहितानि तद्रहिते एव रूपे अत्र भवतः इति भावः, नाम दुस्स्थितिः दुर्भवानि इति षत्वणत्वरहितमेव रूपद्वयं भवति। एतदर्थमेव अत्र उपसर्गत्वस्य प्रतिषेधः उच्यते। तत्रैव अग्रिमवार्तिके यस्य तु उपसर्गत्वं नास्ति तस्य उपसर्गत्वम् अपि सम्पादयामः। तदर्थं वार्तिकान्तरम् अस्माभिः पठितमेव। तत्र अन्तःशब्दस्याङ्किविधिणत्वेषु उपसर्गत्वं वाच्यम् इति वार्तिकं पठितम्। एतेन तत्र अन्तर् इति योऽयं शब्दः तस्य शब्दस्य तत्र अङ्विधौ कर्तव्ये, किविधौ कर्तव्ये, णत्वविधौ च कर्तव्ये उपसर्गत्वं वक्तव्यम्। उपसर्गत्वमत्र उच्यते। एवं खलु। अतः प्रकृते अन्तर्धः अन्तर्धि इत्यादिषु क्रमशः आतश्चोपसर्गे उपसर्गे घोः किः इति आभ्यां सूत्राभ्याम् अन्तर्धः इत्यत्र अङ्, अन्तर्धि इत्यत्र च कि प्रत्ययः सिद्धो भवति। अत्र अन्तर् इति उपपदत्वं भजते। नाम किञ्चन पदं तद्वर्तते, परन्तु उपसर्गत्वं न भजते। तस्य उपसर्गत्वं एषु विधिषु कर्तव्येषु प्रकृते सम्पाद्यते। ह्यः विधिशब्दः यः वर्तते सः कि इत्यनेन एव सम्बध्येत इति उक्तं। तथा चेत् अथवा अङ् इत्यनेन सह अपि सम्बध्येत। तथा चेत् तद् अङ्क्योः विधिः अङ्किविधिः, अङ्किविधिश्च णत्वञ्च अङ्किविधिश्च णत्वञ्च अङ्किविधिणत्वे तयोः अङ्किविधिणत्वयोः इति द्विवचनान्ततया कर्तव्यं। तथापि बहुवचनान्ततया अत्र कृतं वर्तते। नाम पदं बहुवचनान्ततया श्रूयते वार्तिके। अतः प्रकृते वस्तुतः अङ् इति पृथक्, विधिः इति कि इत्यनेन सह एव योजनीयं। किविधिः णत्वेषु च किविधिः अङ्विधौ अङि किविधौ णत्वे च कर्तव्ये। एवं तर्हि तत्र समन्वयनं कर्तव्यं भवेत्। अतः एव बहुवचनम् उपपद्येत, अन्यथा कष्टं खलु। वानव अथवा मध्यमणिन्यायं पुरस्कृत्य विधीतिशब्दस्य सम्बन्धः अङ्किभ्याम् अपि कल्पनीयः, णत्वेन सह अपि कल्पनीयः। यथा देहेली क्वचित् कस्मिंश्चित् स्थाने अथवा कस्यचित् स्थानस्य मध्ये मणिः स्थाप्यते, तस्य प्रकाशः पूर्वमपि भवति, परमपि भवति, बहिः अपि भवति, अन्तः अपि भवति। तद्वत् प्रकृतेपि विधिसम्बन्धः अङ्किभ्यामपि णत्वेनापि अत्र अस्ति इति तत्र यथा मध्यमणिन्यायेन अन्वय सम्बन्धः प्रतिपाद्यते व्याख्यातृभिः शास्त्रकारैर्वा, तद्वत् प्रकृतेपि वक्तुं शक्यते इति मम मतिः। एषा मतिः दोषयुक्ता अपि भवितुमर्हति, यत्नः कश्चन कृतः तावदेव। यदि मध्यमणिन्यायः तद्धितेषु अस्माभिः एकवारं श्रुतः, मन्ये अत्रापि क्वचित् श्रुतः इति स्मरामि, अथवा तत्र व्याख्यायां वयं शृणुमः। भवतु नाम एतावान् विषयः अस्माभिः गते पाठे पठितः नैव। अग्रिमं सूत्रं यद् वर्तते तस्यापि आरम्भः कृतः, तस्य पदविभागः केवलः दृष्टः। कः किं सूत्रं? शेषे विभाषा कखादावशान्त उपदेशे इति। अत्र
तदेव शेषे इति प्रथमान्तं भवति विभाषा क्षन्तव्य शेषे इति सप्तम्यन्तं भवति विभाषा इति प्रथमान्तं भवति अकखादौ इति सप्तम्यन्तं भवति अशान्ते इति सप्तम्यन्तं भवति उपदेशे इत्यपि सप्तम्यन्तं भवति एतावदेव अस्माभिः गते पाठे पठितम् अत्र समस्तपदानि सूत्रे यानि वर्तन्ते तेषां विग्रहः कथम् अपि च तत्र सूत्रे किं किम् अनुवर्तते कश्च सूत्रस्य अर्थः तदिदं तु सर्वं पठनीयं वर्तते किञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः अन्तर्धेति स्त्रियाम् इत्यधिकारे धा धातोः आतश्चोपसर्गे इत्यं टाप् अन्तर्धिरिति उपसर्गे घोः किः अन्तर्भवाणीति आनिलोट् इति णत्वं शेषे विभाषा इति इमाः पङ्क्तयः गतपाठस्य अन्ते अस्माकं क्रमे आसन् अधुना इतः अग्रे अस्माभिः गन्तव्यं वर्तते एतावान् विषयः गते पाठे पठितः अयं च अस्माकं क्रमे बुहादिप्रकरणस्यास्य 32 पाठः सम्पन्नः अधुना तावत् अस्माकं क्रमे प्रकरणस्यास्य 33 पाठः तत्र भवति आरब्धः 33 पाठे अस्मिन् वयं शेषे विभाषाखादावशान्तोपदेशे इति विकल्पेन णत्वविधायकं यत् सूत्रं वर्तते त्रिपादिस्थं तत्सूत्रविषये अग्रे पठामः तत्र व्याख्याता कथयति अग्रे अकखादाविति छेदः नाम एवं रीत्या पदच्छेदः अत्र अवगन्तव्यः इति भावः तत्र अकखादौ अशान्ते इति पदद्वयस्य विग्रहः ज्ञेयः यतोहि अनयोः समासो वर्तते तर्हि अकखादौ इत्यस्य आदौ विग्रहं पश्यामः कश्च खश्च कखौ कखौ आदौ यस्य तत् कखादि अथवा सः कखादिः तस्मिन् कखादौ सम्यक् एवं खलु शेषे विभाषा अकखादौ इत्युक्तं परन्तु अतः न कखादिः अकखादिः तस्मिन् अकखादौ एवं रीत्या अत्र विग्रहः कर्तव्यः सम्यक् ततः अशान्ते इत्युक्तं खलु तस्य विग्रहः कथं ष अन्तः यस्य सः शान्तः सम्यक् ष इति व्यञ्जनमित्यर्थः न शान्तः अशान्तः तस्मिन् अशान्ते तत्र उभयत्रापि बहुव्रीहि समासः अस्माभिः द्रष्टव्यः किञ्च अकखादौ इत्यत्र तु इतरेतरयोगगर्भद्वन्द्वः बहुव्रीहि समासः नैव आम् न कखौ अकखौ अकखौ आदिः यस्य सः अकखादिः एवं खलु एवमेव खलु पदच्छेदः शेषे विभाषा अकखादिः तर्हि अत्र सर्वान्ते न कर्तुं शक्यते बहुव्रीहिं कृत्वा नाम कखौ आदौ यस्य सः कखादिः न कखादिः अकखादिः तथा चेत् इतरेतरयोगद्वन्द्व तत्पुरुष नैतत्पुरुषगर्भबहुव्रीहिः समासः अत्र वर्तते इति नैव तथा बहुव्रीहौ अपि गर्भे स्थापयामः इतरेतरयोगद्वन्द्व बहुव्रीहि गर्भ
नञ् तत्पुरुषसमासः। यथा आदौ इतरेतरयोगद्वन्द्वः कृतः कश्च खश्च कखौ, तदनन्तरं बहुव्रीहिः कृतः कखौ आदौ यस्य सः कखादिः, तदनन्तरं तत्र न कखादिः अकखादिः, तस्मिन् अकखादौ, एवं रीत्या अत्र शक्यः विग्रहः कर्तुं। सम्यक्। ततः अग्रे किं कथयति पश्यामः इति तु अस्माभिः विग्रहचर्चा अत्र कृता। व्याख्याता कथयति नेर्गदनद इति पूर्वसूत्रोक्तधातुभ्यः अन्यः शेषः। इतः पूर्वमेकं सूत्रं पठ्यते, अत्र ग्रन्थे अस्माभिः अग्रे तत् पठिष्यते। कथं वर्तते? नेर्गादनादपातपादघुमास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति देग्धिषु च इत्यस्ति सूत्रम्। तत्र नाम व्याख्याता एतां स्पष्टतां कुर्वन्नस्ति यत् प्रकृते शेषः कः। उक्तातन्यः शेषः भवति इति वयं जानीमः। तर्हि प्रकृतसन्दर्भे नाम प्रकृतप्रकरणे कः विषयः उक्तः अभूत् इत्येतत् तदपि उच्यते। तदेव कथितमेव नेर्गदनद इति पूर्वसूत्रोक्तधातुभ्यः यः अन्यः वर्तते सः अत्र शेषो भवति इति। तदाह नाम अतः तत्र कथयति गदनदादेः अन्यस्मिन्, एवं खलु। तत्र सूत्रार्थः उच्यते। पश्यन्तु, उपदेशे कादिखादिशान्तवर्जे, एवं खलु। नाम धातुः सः कादिः न स्यात्, सः धातुः खादिः न स्यात्। उपदेशावस्थायां सः च धातुः षकारान्तः न स्यात्, मूर्धन्यषकारान्तः न स्यात्। कादिखादिशान्तवर्जे गदनदादेः अन्यस्मिन् धातुः परे, यतोहि अयमर्थः कुतः? शेष इत्यस्मात् लब्धः, एवं खलु। नेर्गदनद इत्यत्र ये धातवः पठिताः, तत्र के धातवः पठिताः इति चेत् तेषां परिगणनं तत्रैव कृतं वर्तते, नेर्गदनदपद इत्यादि। विशेषेण तु तत्सूत्रं यदा अग्रे पठिष्यते तदा सर्वस्यापि धातोः सूक्ष्मतया परिचयं प्राप्स्यामः। सम्यक्। तर्हि किं कथयति? अन्यस्मिन् धातुः परे उपसर्गस्थात् निमित्तात् परस्य, नाम उपसर्गे यदि निमित्तं वर्तते अणत्वस्य कृते, किं निमित्तं भवति? रेफः भवति, षकारः भवति, वार्तिककारमते ऋ वर्णः अपि भवति, एवं खलु। उपसर्गात् निमित्तात् परस्य नेः नस्यणत्वं वा स्यात्। नाम नि इति यः वर्तते, नि इति प्रादिः वा उपसर्गो वा यः वर्तते, तस्य यः नकारः, तस्य नकारस्य णत्वम् अर्थात् णकारादेशः विकल्पेन भवति इति भावः, एवं खलु इत्यस्ति। अत्र वयं रूपद्वयं साक्षात् द्रष्टुं शक्नुमः। मूले रूपद्वयं प्रदत्तं, प्रणिभवति प्रनिभवति इति। एकं रूपमत्र प्रणिभवति इत्यपि सम्भवति, अपरञ्च रूपम् अत्र प्रनिभवति अर्थात् णत्वरहितं रूपं तदपि सम्भवति, एवं किल। तर्हि तदेव नाम अत्र यानि यानि निमित्तानि शेषे विभाषा कखादावशान्तोपदेशे इत्यस्मै सूत्राय अपेक्षितानि वर्तन्ते तानि सर्वाणि अपि सन्ति। तत्र नाम किमित्युच्यते चेत् अयं धातुः शेषकोटौ अन्तर्भवति। कः? भूधातुः। नाम गदनदादिषु न पठितः। अयं धातुः
अकादिः वर्तते, अखादिः अपि वर्तते, अशान्तोऽपि वर्तते। अर्थात् अकखादिः, अस्य आरम्भे ककारोऽपि नास्ति, अस्य आरम्भे खकारोऽपि नास्ति, न च अस्य अन्ते षकारः वर्तते। अस्य आरम्भे तु भकारः वर्तते, अन्ते च अस्य ऊकारः वर्तते। अतः अस्य स्थाने तत्र नाम नि इति यः वर्तते तस्य नकारस्य यः नाम नि इति प्र उपसर्गपूर्वकं नि इति प्र अपि च नि इति उपसर्गद्वयपूर्वकः अत्र भूधातुः भवति। नि इत्यस्य यः नकारः वर्तते तस्य नकारस्य णत्वं भवति। अतः प्रणि भवति प्रनि भवति इति रूपद्वयं तत्र सिद्धं भवति। सम्यक् विकल्पेन णत्वम् एतेन सूत्रेण भवति, तावदेव। इदम् उदाहरणं भवति। विशेषेण किञ्चन अन्यदपि उदाहरणमत्र यदि अस्ति, यदि स्यात् तर्हि अग्रे उदाहरिष्यते। किञ्च अन्यद् उदाहरणं नूनं भवितुमर्हति। तादृशं धातुं स्वीकुर्वन्तु यः गदनदादिषु न पठितः, यः च अकखादिः वर्तते, किञ्च शान्तः नास्ति। तं धातुम् अत्र प्रनि एते इति आभ्यां परतः यदि पठिष्यामः विकल्पेन णत्वं कर्तुं शक्यते। परन्तु यानि तु वर्जितानि निमित्तानि शेषपदार्थद्वारा, शेषपदद्वारा अथवा अकखादौ इति पदद्वारा अथवा अशान्त इति पदद्वारा तानि तद्युक्तानि धातुरूपाणि अथवा तद्युक्ताः धातवः परतः नापेक्षिताः। सम्यक्, तदा चेत् अणत्वं न भविष्यति। एवं खलु इति अत्र बुद्धौ अस्माभिः स्थापनीयम्। सम्यक्, अस्तु। उदाहरणं तु अस्य सूत्रस्य सिद्धम्। अधुना अत्र केचन विशेषाः अग्रे सन्ति उच्यमानाः, ते अपि अस्माभिः पठनीयाः। तत्र कथयति व्याख्याता। किं कथयति चेत् ननु णत्वप्रकरणं संहिताधिकारस्थम्। एवं खलु, णत्वप्रकरणं यद् वर्तते तत् संहिताधिकारे अन्तर्भवति। तयोर्युवावच संहितायाम् इति चिन्तयामि। यतोहि षष्ठाध्याये संहितायाम् इति अस्ति, तत्तु अस्ति एव, तदेव संहिताधिकारः इति नास्ति खलु। अष्टमाध्यायस्य द्वितीयपादस्य अष्टोत्तरशततमं सूत्रं भवति, तयोर्युवावच संहितायाम्। णत्वप्रकरणं तु तत्र अष्टमाध्यायस्य चतुर्थे पादे भवति। चतुर्थपादस्य अष्टोत्तरशततमं च सूत्रं तद् भवति। सम्यक्। इतः प्राक्तने कस्मिंश्चित् सूत्रे संहितायां नाम तयोर्यवावत् संहितायाम् इति अनन्तरं, नाम एतस्मात् अनन्तरम् इतः च पूर्वं शेषे विभाषा मध्ये क्वचित् संहिताधिकारः आरब्धश्चेत् तद्द्रष्टव्यं। प्रायः नास्ति। तयोर्युवावच् संहितायाम् इति अष्टमाध्यायस्य द्वितीयपादस्य अष्टोत्तरशततमात् सूत्रादेव अत्र संहिताधिकारः स्वीकर्तव्यः। सम्यक्। तर्हि एषा तु स्पष्टता भवति। इको यणचि इत्यत्र नाम इति षष्ठाध्याये यत् सूत्रं पठितं वर्तते, यानि सूत्राणि इको यणचि इत्यादीनि, तानि अपि संहितायामेव कार्याणि कुर्वन्ति। परन्तु तत्र संहितायाः निर्वाहः कथम् इति चेत् तत्र संहितायाम् इति तत्रापि एकः अधिकारः पृथक्तया कृतः वर्तते। एवं खलु। सः तु अत्र यावत् अनुवृत्तिं न भजते। अतः तयोर्युवावच् संहितायाम् इत्यत्र विद्यमानः अधिकारः एव अत्र ग्राह्यः। किमर्थम् इदं सर्वम् उच्यमानं वर्तते? किमर्थम् अत्र संहिताधिकारः स्मर्यमाणः वर्तते?
इत्येतत् तद् अग्रे उच्यते। ततश्च नाम पूर्वमुक्तवान् ननु अणत्वप्रकरणं संहिताधिकारस्थं कथयति। ततश्च अविवक्षितायां संहितायाम् उपसर्गात् परत्वाभावात् णत्वाभावः। एवं खलु। नाम यदा संहिता न विवक्षिता, यतोहि संहिता विवक्षाधीनं भवति खलु। कथयति तदेव न ततश्च अविवक्षितायां संहितायां नाम प्रनि इति एतेन सह भवति इति संहितया न लिखामः। संहिता च नाम अतिशयेन सन्निधिः, परसन्निकर्षसंहिता इत्यत्र खलु पठिता संहिता, अतः सा संहिता स्मर्तव्या अत्र। कथयति संहितायाम् उपसर्गात् परत्वाभावात् णत्वाभावः। नाम अत्र नाम अविवक्षितायां संहितायाम् इत्युच्यते। नाम संहिता न विवक्षिता वक्तुं नेष्यते संहिता। अतः उपसर्गात् परत्वाभावात् णत्वाभावः भवति। यतोहि उपसर्गात् परत्वं कदा लभ्यते? यदा संहिता अस्ति तदा एव। एवं खलु। अग्रे कथयति विवक्षितायां तु णत्वमिति विकल्पसिद्धेः किमिह विभाषाग्रहणेन। एवं खलु। यदा संहिता विवक्षिता तदा णत्वं भविष्यति, यदा संहिता न विवक्षिता तदा णत्वं न भविष्यति। अतः प्रणि भवति इति रूपं संहितायां, संहिता विरहे प्रणि इति किञ्चित् दूरे, भवति इति किञ्चित् दूरे भवति, मध्ये व्यवधानम् अथवा अतिशयेन सन्निधिः यदा न भवति। एवं खलु। तदा अणत्वं भविष्यति। एवं रीत्यैव तत्र विकल्पसिद्धिः भविष्यति खलु। नाम एकस्मिन् पक्षे णत्वं न भवति, अपरस्मिन् पक्षे णत्वं भवति इति णत्वभावः णत्वाभावश्च इति उभयमपि सेत्स्यति खलु, रूपद्वयं लप्स्यते खलु। आम्, एकं यत् पदं वर्तते तस्मिन् पदे किञ्चित् संहिता न द्रक्ष्यते इति विषयः सत्यं, यस्मिन् पदे णत्वं न भविष्यति। नाम प्रनि इत्यनेन सह भवति इति अतिशयेन सन्निधिद्वारा न दृश्येत। एवं खलु। अतः किमर्थं विभाषाग्रहणं कर्तव्यम् इति आक्षिप्यते। नाम विभाषाग्रहणं व्यर्थं खलु, तस्य अपेक्षा नास्ति खलु। कथयति इत्यत आह, नाम अतः एव तत्र कथयति इति भावः। किं कथयति तदुच्यते। इहोपसर्गाणामिति तत्र मूले उच्यते। पश्यन्तु, इहोपसर्गाणाम् असमस्तत्वेऽपि संहिता नित्या। एवमस्ति। नाम इह प्रकृतप्रसङ्गे उपसर्ग नाम धातूनाम् अपि च उपसर्गस्य यत्र विषयः वर्तते तत्र उपसर्गाणां नाम उपसर्गाः ये वर्तन्ते तेषाम् असमस्तत्वे अपि, नाम समासः नास्ति चेदपि, समासः नाम तदेव तत्पुरुषः अव्ययीभावः इत्यादिः, सः च असमासः कुतः? यतोहि सुबन्तस्य तिङन्तेन समासः न भवति इति अस्माभिः सिद्धान्तः श्रुतः पूर्वं। नाम लोके न भवति, वेदे तु भवति, अनुव्यचलत्, पर्यभूषयत् इत्यादिषु। लोके अपि अल्पाः विशिष्टाः एव विरलाः अतिविरलाः प्रयोगाः ये लोके यथावत् प्रयुज्यमानाः वर्तन्ते, तत्र तिङन्तेनापि समासः दृश्यते, जहिजोडम् इत्यादिषु। तच्च अस्माभिः मयूरव्यंसकादयश्च इत्यत्र पठितमासीत्, भवन्तः स्मरेयुः। सम्यक्। तर्हि अत्र किमुच्यते? इह मूले पश्यन्तु, इह उपसर्गाणाम् असमस्तत्वे अपि संहिता नित्या।
नाम प्रणिभवति इत्यादिषु प्रयोगेषु तत्र उपसर्गाः ये वर्तन्ते तेषां नाम असमस्तत्वे सत्यपि नाम समासः नास्ति चेदपि संहिता या वर्तते सा संहिता नित्यतया भवति इति कश्चन व्याकरणशास्त्रगतः नियमः। एवं खलु। एतादृशनियमप्रतिपादने प्रमाणं किम् इति जिज्ञासा जायेत। तदर्थम् अग्रे कथयन्नस्ति। किं पश्यन्तु। उक्तमिति केन उक्तम् इति चेत् तदेव कथ्यते हरिणा इति शेषः नाम भर्तृहरिमहोदयेन इत्थम् उक्तं। किम् उक्तं? तदर्थं कारिका पठनीया। तत्र कारिका अस्ति नाम श्लोकः वर्तते कश्चन प्रसिद्धः श्लोकः भवद्भिः पठितः स्यादेव, परन्तु अयं श्लोकः कौमुद्यां तावत् अत्र उच्यमानः वर्तते। अवसरं दृष्ट्वा ग्रन्थकारेण इदम् उच्यमानं वर्तते। कथं? संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इत्यस्ति। कथम् अन्वयः एवमस्ति यत् संहिता एकपदे नित्या। एकपदमित्यनेन किम् अत्र विवक्षितं तद्व्याख्यातं कथयति पश्यन्तु। अत्र एकपदे इत्यनेन अखण्डपदं विवक्षितम् इति। एवं खलु। एकपदेन अखण्डपदं नाम असमस्तपदं, समासः यत्र न भवति इति भावः। कथमेवमुच्यते यत् अखण्डपदम् अत्र विवक्षितम् एकपदेन इत्यनेन? कथयति नित्यासमासे इति लिङ्गात्, नाम तत्रैव तृतीयपादे नित्यासमासे इत्युच्यते। एवं खलु। तर्हि समासविषयः यत्र नास्ति सः विषयः एव नूनं पूर्वं चर्चितः। क्व? प्राक्तनयोः पादयोः इति भावः। तत्र एकपदे इत्यनेन असमस्तपदत्वं गम्यते। नाम समानं पदं, नाम एकमेव पदं, समानं पदम्। एवं खलु। अखण्डपदं यच्च अटकुवाङ्नं व्यवायेपि इत्यत्र यथा अस्माभिः पठितं, तत्र रसाभ्यां णोनः समानपदे इत्यतः समानपदे इत्यस्य अनुवर्तनं भवति खलु। तद्वदेव अत्रापि समानपदं नाम अखण्डपदम् असमस्तपदम् इति भावः। अन्यथा नित्यासमासे इति न कथयेत्। नित्यासमासे इति परिगणनं कृतं खलु पृथक्तया। तत्परिगणनकारणादेव प्रकृते प्रथमे पादे संहितैकपदे नित्या इत्यत्र संहितैकपदे इत्यत्र एकपदे इत्यनेन अखण्डपदमेव गृह्यते। एकपदे इति अखण्डपदत्वं नाम तत्र असमस्तपदं गृह्यते भवतु नाम। तदेव अखण्डत्वं च पदभिन्नोत्तरखण्डकत्वम्। अखण्डत्वं किं भवति? पदभिन्नोत्तरखण्डकत्वं नाम पदभिन्नम् उत्तरखण्डकत्वं। पदभिन्न उत्तरखण्डकत्वं नाम तत्र अन्यत् पदम् अपरं किमपि न स्यात्। एकमेव पदं स्यात्। पदभिन्न उत्तरखण्डकत्वं
नाम प्रकृते उत्तरपदत्वेन किमपि अन्यत् नाम तत्पदम् अथवा उत्तरपदत्वेन तस्मात् परतः किमपि न भवेत् इति भावः। एकमेव तत्र पदं भवतु इति भावः। पदभिन्नम् उत्तरखण्डकत्वं नाम उत्तरखण्डं पदभिन्नं स्यात् एवं खलु, तद् अखण्डत्वम् इति भवति। एवं किल कथयति। अन्यथा राजीयति इत्यादौ अतो गुणे इति शपा पररूपम् एकादेशः पक्षे च न स्यात् इति। एवं खलु, तत्र राजानम् आत्मनः इच्छति इति विग्रहे सति राजन् इति शब्दात् क्यच प्रत्ययः भवति। राजन् य क्यचः य अवशिष्यते। तदनन्तरं राज य इति खलु भवति। कथयति राजीयति नाम राजय इति भवति, नकारलोपः भवति। राज इत्यत्र जकारोत्तरवर्ती यः अकारः वर्तते तस्य ईत्वं भवति क्यचि च इत्यनेन, तदग्रे पठिष्यते। राजीय इति नामधातुः सिद्धः भवति। तदनन्तरम् अत्र सुपप्रत्ययः आयाति। ततः तस्य सुपः स्थाने क्षन्तव्यः तिप् प्रत्ययः आयाति। राजीयति शप प्रत्ययः विकरणत्वेन अत्र लभ्यते। राजीय अति सम्यक्। इदानीं राजीय अ इत्यनयोः अतो गुणे इत्यनेन पररूपं क्रियते। कथयति अन्यथा राजीयति इत्यादौ अतो गुणे इति शपा पररूपम् एकादेशः पक्षे न स्यात्। नाम पररूपम् इत्याख्यः एकादेशः न भवेत् इति। पररूपम् एकादेशपक्षे न स्यात्। वस्तुतः एकादेशस्य तत्र विकल्पः अस्ति इति नास्ति। अतः पक्षे इति किमर्थं कथयन् अस्ति इति तु द्रष्टव्यम्। एवं खलु। कदा न स्यात्? यदि अखण्डत्वं च भिन्नपदोत्तरखण्डत्वम् इति न स्वीक्रियेत। अत्र राजीय एतस्मात् शप् इति प्रत्ययः विधीयते। सम्यक्। तर्हि प्रकृते राजन् श राजन् अ तदेव क्यचपि विधीयते किल। ईत्वं च विधीयते। राजीय अ। इदानीं प्रकृते राजीय अ इत्यवस्थायाम् अतो गुणेन पररूपं भवति। राजीय इत्येव नामधातुः सिद्धो भवति। तर्हि प्रकृते संहितायाम् एवं खलु संहिता प्रकृते असमासत्वात् भवत्येव। नाम अखण्डपदत्वात् भवत्येव। नाम नित्यतया संहिता भवत्येव इति भावः। कुतः? समानपदत्वम् अस्ति। समानपदत्वं नाम अखण्डपदत्वम् अस्ति। अखण्डपदत्वं नाम पदभिन्नोत्तरखण्डत्वम्। अत्र पूर्वखण्डः कः वर्तते? राजीय। उत्तरखण्डः कः वर्तते? राजीय इत्येतस्मात् उत्तरखण्डत्वेन यः श्रूयते तस्य उत्तरपदत्वं नास्ति। अतः राजीय इत्यवस्थायां तत्र नित्यतया सन्धिकार्यं संहिताकार्यम् अतो गुणे इति भवति इति भावः। तत्र विकल्पः एव नास्ति। कुतः? संहिता नित्या अस्ति। अतः कारणात् नित्या संहितैकपदे नित्या इति। परन्तु एकपदं नाम किम्? अखण्डपदम्। अखण्डपदत्वं च नाम किम्? अखण्डं च भिन्नोत्तरखण्डत्वम्। अखण्डत्वं च क्षन्तव्य अखण्डत्वं च पदभिन्नोत्तरखण्डत्वम्। उत्तरखण्डं यद् वर्तते तत् पदभिन्नं स्यात्।
पदभिन्नं चैतत् उत्तरखण्डं च, यदि उत्तरखण्डं क्वापि अस्ति तर्हि, एवं खलु, तत् वस्तुतः असमस्तपदम् इत्युच्यते। अत्र किञ्चित् विचारः सूक्ष्मः अस्ति, उदग्रन्थश्च अस्ति, परन्तु एतावता णत्वविषये यावत् श्रुतं तावत् सम्यक् स्पष्टम् अस्ति यदि, तर्हि अत्रत्यस्य विषयस्य अवगमनाय वस्तुतः तथा महान् क्लेशः आयासो वा न स्यात्। कथयति इत्यादौ अधोगुणे इति शपापररूपम् एकादेशः पक्षे च न स्यात्। पक्षे, आम्, अधुना विषयः स्पष्टः, पक्षे इति। यदि अत्रापि विकल्पेन संहिता स्यात् तर्हि संहिता भावपक्षः एकः स्यात्, संहितापक्षश्च अपरः स्यात्। संहिता यत्र स्यात् तत्रैव अधोगुण इत्यनेन पररूपं स्यात्। संहिता यत्र नास्ति तर्हि तु तत्र कामचारः। अतोगुणे पररूपं कर्तव्यम्, अधोगुणे इत्यनेन पररूपं कर्तव्यम् अथवा न कर्तव्यम् इति कामचारः विशिष्टो भविष्यति। सम्यक्। अतः प्रकृते नाम संहितैकपदे नित्या इत्यत्र संहिताविषयः जागरूकतया ज्ञातव्या, अपि च तत्र अखण्डत्वं किं भवति तस्य अखण्डत्वस्य विषये अपि अखण्डत्वं च पदभिन्नोत्तरखण्डत्वम् इति विषयः अत्रैव अस्माभिः सम्यक्तया स्पष्टीकर्तव्यः। अतः संहितैकपदे नित्या, नित्या धातूपसर्गयोः इत्येतस्मिन् विषये तु पठनीयम् अस्ति। एवं खलु। ततः अग्रे किम् उच्यते तदपि पश्यामः। कथयति, आम्, अग्रे तु भिन्नः विषयः अस्ति। कारिकायां तावत् एतावत् एव उक्त्वा कारिकायाः अथवा श्लोकस्य विषयः अत्र उपसंहृतः वर्तते। तर्हि श्लोकस्य अर्थमितोपि पश्यामः। संहितैकपदे नित्या नाम एकमेव पदम्, अखण्डपदं यदि वर्तते तत्र संहिता नित्या भवति, नित्यतया प्रवर्तते। नित्या धातूपसर्गयोः इत्यस्ति। धातुनि उपसर्गे च अपि एषा संहिता नित्या भवति। अपि च यत्र यत्र संहिता तत्र तत्र सन्धिकार्यमपि, यतो हि सन्धिकार्यं संहिताधिकारे पठितं भवति। अतः ततश्च तत्र नित्यासमासे वाक्ये तु सा विवक्षाम् अपेक्षते। नाम सैव संहिता समासे नित्या भवति, समासे अखण्डपदत्वं भवति, न तु खण्डपदत्वं भवति। समासे नित्या, वाक्ये तु सा विवक्षाम् अपेक्षते। वाक्ये तु विवक्षाधीनतया भवितुम् अर्हति एषा संहिता इति भावः। सम्यक्। तत्र मूले अपि उक्तं स्वयं ग्रन्थकारेण, इह उपसर्गाणाम् असत्त्वे अपि संहिता नित्या इति तदुक्तम्। संहितैकपदे नित्या नित्यधातुसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते। इदानीं वाक्यस्य उदाहरणम्, अत्र उदाहरणानि अपि एकमेकं स्वीकर्तुं शक्यते खलु। संहितैकपदे नित्या इत्यत् प्रणिभवति, प्रणिभवति इत्यादिषु नित्यतया संहिता भवति। नित्या धातुपसर्गयोः, अत्र धातोः उपसर्गस्य चापि उदाहरणम् इदमेव भवति। किं? प्रणिभवति, प्रनिभवति। सम्यक्। नित्या समासे, समासे तु नित्यतया सन्धिकार्यं भविष्यत्येव, विकल्पो नास्ति। वाक्ये तु सा विवक्षामपेक्षते। यदि वाक्यं तत्र किञ्चन वर्तते तर्हि तु विवक्षाधीनं, यथा प्रयोक्तुः इच्छति तद्वत् तत्र वाक्यस्य प्रयोगः अत्र कर्तुं शक्यः इति। सम्यक्। संहितायाः प्रयोगः अत्र कर्तुं शक्यः इति। तत्र अपेक्षितं चेत् संहितां विधाय सन्धिकार्यं क्रियतां, नापेक्षितं यदि अनापेक्षितं तर्हि तद् अस्माभिः सन्धि अभावः अथवा सन्धिभावः इति उभयमपि स्वतन्त्रतया स्वेच्छया कर्तुं शक्यते।
यथा अहं विद्यालयं गच्छामि, अत्र मया सन्धिः कृतः, परसवर्णसन्धिः कृतः। अहं विद्यालयं गच्छामि, अनुस्वारः प्रयुक्तः यदि, तर्हि तत्रापि अनुस्वारोऽपि तत्र विशेषणसन्धिकार्यं नास्ति। अस्ति वस्तुतः मौनुस्वारः इत्यनेन अनुस्वारः विधेयः। तदनन्तरम् अहं विद्यालयम् इत्यत्र अनुस्वारः एव अहम् इत्यत्र लभ्यते इति भावः। सम्यक् अग्रे कथयति व्याख्याता। वस्तुतः एतावता कारिका अत्र व्याख्याता। कारिकां व्याख्याय ततः अनन्तरम् अन्यः कश्चन विशेषः अत्र उच्यमानः वर्तते, तत्र इङ्गितं करोति। अर्थनिर्देशश्च इति तत्र मूले पश्यन्तु, सत्ताद्यर्थनिर्देशश्चोपलक्षणं, तत्र कश्चन लेखनदोषः जातः वर्तते मम पुस्तके। क्ष इति न दृश्यते, अतः तद् योजयितुं शक्यते। सत्ताद्यर्थनिर्देशश्चोपलक्षणं कथयति, नाम कोऽभिप्रायः तत् कथयति। धातुपाठे भूसत्तायाम् इत्याद्यर्थनिर्देशः इत्यर्थः इति। नाम भूसत्तायाम् एतद्वृद्धौ इत्येवं रीत्या यः अर्थनिर्देशः वर्तते, सः अर्थनिर्देशः, सत्ताद्यर्थनिर्देशः। किमुक्तम्? उपलक्षणं नाम प्रदर्शनमात्रम् इत्यर्थः। व्याख्यात्रा उच्यते नाम प्रदर्शनमात्रं। कोऽभिप्रायः प्रदर्शनमात्रम्? एवं खलु, नाम तद् सामान्येन अस्य धातोः अयम् अर्थः वर्तते इत्येतदर्थं। नाम अस्य धातोः अयमेव अर्थः इत्येतदर्थं न इति भावः। सम्यक् कथयति, ननु अर्थान्तरपरिसङ्ख्या कुतो न स्यात् इत्यतः। नाम अर्थान्तरपरिसङ्ख्या नाम यः अर्थः निर्दिष्टः, सः अर्थः एव भवति, अन्यः अर्थः तु अत्र परित्यक्तो भवति, अन्यस्य अर्थस्य तु निषेधः अत्र गतः भवति। भू इति धातोः सत्ता नाम सत्ता इत्येव अर्थः, अन्यः अर्थः न स्वीक्रियते, तथा कुतो न भवति, अर्थात् तथा न भवति, वस्तुतः तथा न भवति। नाम सत्ता इत्येव अर्थः इति नास्ति। कुतः? धातूनाम् अनेकार्थत्वात्। नाम धातूनाम् एकः एव अर्थः अथवा कश्चन निश्चितः एव अर्थः भवति इति नास्ति, धातूनाम् अनेकार्थः तत्र भवति। अयञ्च विषयः स्वयं तत्र सूत्रकारेण तत्र ज्ञाप्यते, तच्च अनुपदमेव स्फुटीभविष्यति ग्रन्थे। किञ्चिदेतावता बहुत्र स्पष्टीकरणं जातम् अपि अस्ति। समीचीनम्। कथयति इत्यत आह किमाह उदाहरति, तत्र किं, यागात् स्वर्गो भवति इत्यादौ उत्पद्यते इत्याद्यर्थात् यागात् स्वर्गः भवति इति किञ्चन वाक्यं। तत्र यागात् स्वर्गस्य सत्ता अस्ति इति अर्थः न, परन्तु यागात् स्वर्गस्य सत्ता नाम यागात् यः स्वर्गः वर्तते सः स्वर्गः उत्पद्यते, तदेव तत्र आदिशब्दस्य ग्रहणं कृतं खलु, एवमेव आदिशब्देन तत्र अन्यत्रापि बोध्यं। यागात् स्वर्गः भवति इत्यादौ उत्पद्यते इत्याद्यर्थः। कथयति व्याख्याता, न च यागात् स्वर्गः भवति इत्यादौ उत्पत्त्यादौ लक्षणा कुतो न स्यादिति वाच्यं। नाम उत्पत्त्यर्थपरः अर्थः तत्र लक्षणैव स्वीकर्तुं शक्यते इति न वाच्यं। कुतः? प्रयोगप्राचुर्यसत्त्वात्।
नाम लक्षणा एषा नास्ति। अत्र अयं तु प्रसिद्धः प्रयोगः वर्तते, प्राचुर्येण अयं प्रयोगः क्रियते, आधिक्येन क्रियते। लाक्षणिकाः प्रयोगाः विरलाः भवन्ति, प्राचुर्येण न क्रियन्ते, अभिधाकोटौ च प्रविष्टाः भवन्ति। एवं खलु। अतः प्रकृते उत्पत्त्यर्थः धातोः एव अर्थः तत्र ग्राह्यः, स च धातोः अर्थः अयमेव इति न। धातूनाम् अनेकार्थत्वं भवति इति सिद्धान्तं स्वीकृत्य प्रतिपादनीयः। सम्यक् कथयति, पाणिनिर्हि धातुपाठे धातून् कांश्चित् अर्थान् कांश्चित् अर्थरहितान् पठति इति चुटु इति सूत्रभाष्ये स्थितं। सूत्रभाष्ये नाम अत्र अस्तु वयम् उदाहरणानि दृष्ट्वा प्रयोगान् दृष्ट्वा तु निर्णयं कुर्मः एव यद्धातूनाम् अयमेव अर्थः इति। धातूनाम् अनेकः अर्थः भवितुमर्हति, परन्तु भाष्यकारः अपि स्वयं कथयन् अस्ति। पश्यन्तु क्व चुडु इति भाष्ये पाणिनिः हि धातुपाठे धातून् कांश्चित् नाम कांश्चित् धातून् अथवा कांश्चन धातून् अर्थसहितान् कांश्चन अर्थरहितान् अर्थात् कांश्चन धातूंश्च अर्थरहितान् पठति इति चुटु इति सूत्रभाष्ये स्थितम्। एवं खलु। अतः मूले या पङ्क्तिः उक्ता किं नाम सत्ताद्यर्थनिर्देशश्चोपलक्षणं भवति, नाम प्रदर्शनमात्रमेव तत्र वर्तते, स एव अर्थः इति न, परन्तु अन्योपि अर्थः तत्सदृशः वा अथवा तद्भिन्नो वा अर्थः तस्य धातोः भवितुमर्हति। तत्र उदाहृतमपि यागात् स्वर्गो भवति इत्यत्र भवति इत्यस्य उत्पद्यते इति अर्थः ग्राह्यः। किञ्च अग्रे कथयति व्याख्याता, न चातिप्रसङ्गशङ्क्यः अनेकार्थाः अपि धातवः भवन्ति इति भाष्ये अपि शब्देन प्रयोगानुसारित्वा अवगतेः इति। एवं खलु। नाम तर्हि तु अतिप्रसङ्गो नाम यः कोऽपि अर्थः यस्य कस्यापि धातोः भवेत् इति कश्चन कथयेत्, तथापि न शङ्कनीयं। न यत्किमपि मनसि आगतं तत् कस्यचिदपि धातोः अर्थं परिकल्प्य तत्र अस्य धातोः अयमर्थः भवति, न तथा न। अनेकार्थाः धातवः भवन्ति सत्यं, तदेव कथयन्नस्ति अग्रे, अनेकार्थाः अपि धातवः भवन्ति इति भाष्ये अपि शब्देन प्रयोगानुसारित्वावगतेः। नाम अपि इत्यनेन तत्र किं गृह्यते, नाम धातवः अनेकार्थाः भवन्ति, परन्तु शिष्टप्रयोगान् अनुसृत्य ते प्रयोगाः व्यवहृताः स्युः, शिष्टैः व्यवहृताः स्युः, वाङ्मये दृश्यमानाः स्युः, प्रामाणिकैः आप्तैः पुरुषैः अनुमताः स्युः। शिष्टलक्षणम् अग्रे वक्ष्यते। पृषोदरादिनि यथोपदिष्टम् इति सूत्रे भाष्ये उच्यते। अस्मिन्नार्यावर्ते आर्यनिवासे अलोलुपाः कुम्भिधान्याः किञ्चिदन्तरेण कस्याश्चित् विद्यायाः कस्याश्चित् पारङ्गताः तत्र भवन्तः शिष्टाः इति शिष्टलक्षणम् उक्तमस्ति। शिष्टत्वेन भाव्यं नाम महत्तपः तत्र भवति। कश्चन कोटिजनेषु एकः भवति तादृशः। तथा कुम्भिधान्यः नाम परिमितमेव धान्यं स्थापयति सविधे, यावत् भोक्तुमपेक्षितं तावदेव लघुकुम्भ्यां यावत् धान्यमायाति तावदेव स्थापयति। अलोलुपाः भवन्ति, आर्यावर्तवासी भवति, अस्मिन् आर्यावर्ते आर्यनिवासे इति उक्तं तत्र साक्षात्। सः आर्यः भवति,
आर्यो नाम श्रेष्ठः। अस्मिन् अस्य भारतभुविः भुवः नाम अस्याः भारतभुवः नाम आर्यावर्तम्। विद्यासु सः पारङ्गतः स्यात्, तादृशः स्यात्, तादृशः शिष्टः, तेन चेष्टितः प्रयोगः। अत्र अस्मिन् विषये वयम् इतोपि अग्रे श्रोष्यामः, पठिष्यामः, शृण्वन्तः अपि स्मः तत्र प्रकरणेषु। विशेषेण महाभाष्यम् इत्यत्र बृहदरादीनि यथोपदिष्टम् इति सूत्रं द्रष्टव्यम् महाभाष्यग्रन्थे। प्रकृते तु चुटु इत्यत्र अयं विषयः उक्तः, नाम तत्र अपिग्रहणसामर्थ्यात् नाम प्रयोगानुसारित्वं पुरस्कृत्य एव धातूनाम् अनेकार्थत्वं प्रतिपादनीयं। यत्किमपि बुद्धौ आयाति तथा तु न प्रतिपादनीयम्। भूधातोः पतति इति अर्थः केनापि उच्यते यदि भवान् कः, भवान् शिष्टो वा इत्येव तत्र आदौ विचारणीयम्। एवं खलु, अर्थात् प्रयोगपरिपाटीं वीक्ष्यैव तत्र धातूनाम् अनेकार्थत्वं ग्राह्यम् इति भावः। कथयति सर्वेषु धात्वर्थनिर्देशस्त्वाधुनिकः इति। नाम तर्हि धातुपाठे सर्वेषामपि धातूनाम् अर्थनिर्देशः खलु दृश्यते। सः कुतः आयातः इति सर्वेषामपि धातूनाम् अर्थः सूत्रकारेण स्वयं नोक्तः। इत्येतत् सः तु आधुनिकः, नाम पाणिनेः उत्तरवर्तिभिः तस्य एव धातुपाठः, तस्य एव विविधं व्यवहारं दृष्ट्वा अथवा तदेव प्रयोगपरिपाटिं दृष्ट्वा तेषां धातूनाम् अर्थः लिखितः। कथयति एवं च सेधतेर्गतौ इति सूत्रे गतौ इत्युपादानात् षिधगत्याम् इत्यादि निर्देशः अपाणिनीयः एव इति दिक्। न सूत्रकारः सेधतेर्गतौ इति सूत्रे गतौ इति अर्थकथनं करोति। सेधतेर्गतौ षिधधातोः गत्यर्थकः गत्यर्थे किमपि भवति, तत्र कार्यम् उच्यते। एवं खलु, तत्र ण्यन्ते प्रायः अयं विचारः विचार्यते। नैव षत्वविषये गत्यर्थकस्य सेधतेः षत्वं स्यात् इति तत्र उच्यते। तर्हि तत्र अर्थनिर्देशः क्रियते सूत्रकारेण सेधतेर्गतौ। कथयति इति सूत्रे गतौ इति उपादानात्, गतौ इति तत्र ग्रहणं कृतं। षिधगत्याम् इति निर्देश इति अर्थनिर्देशः, नाम षिधगत्याम् इति यः अर्थनिर्देशः कृतः वर्तते सः अपाणिनीयः एव, सः न पाणिनीयः इति दिक्। नाम एवं रीत्या अत्र अवगन्तव्यं। नाम षिधगत्याम् इति यः अर्थनिर्देशः धातुपाठे दृश्यते सः निर्देशः अपाणिनीयः वर्तते। एवं खलु, नाम सेधतेर्गतौ इत्यत्र विशेषेण सः यदि नाम गतिः इत्येव यदि अर्थः स्यात् तर्हि विशेषेण सेधतेर्गतौ इति कुतः कथयेत्? निश्चयेन अन्योपि कश्चन अर्थः तत्र वर्तते। अतः परन्तु पाणिनेः सेधतेर्गतौ इति दृष्ट्वा केनचन पश्चात् षिधगत्याम् इति लिखितं। गत्यां गतौ एकः एव विषयः, परन्तु ततः भिन्नोपि अर्थः वर्तते इति पाणिनेः अयमेव व्यवहारः, सेधतेर्गतौ इति व्यवहारः ज्ञापयति। अतः तेन वस्तुतः तत्र अर्थनिर्देशः एव न कृतः क्व धातुपाठे, षिधगत्याम् इति तेन नोक्तम्। एवं खलु इति एकः पक्षः, अत्रापि विद्वांसः विप्रतिपद्यन्ते। अपरः पक्षः नाम सेधतेर्गतौ इति विशेषेण गत्यर्थः गृहीतः खलु सूत्रकारेण, तर्हि निश्चयेन गत्यर्थात् भिन्नः अर्थः अपि अस्य धातोः वर्तते इति ज्ञापितम् अत्र आचार्येण इत्यपि अत्र उच्यते। पाणिनिः एव धातूनाम् अर्थनिर्देशः नाम यावतां वा सः अर्थनिर्देशं धातुपाठे कृतवान्, तत्र सूत्रकारः एव कृतवान्, पाणिनिरेव कृतवान् इति कश्चन पक्षः। सम्यक्।
न कृतवान् इति च कश्चन पक्षः विद्वत्सु राजते। यद्यपि उभयविधपक्षः अत्र न चर्चितः, वयं तु व्याख्यातुः अनुसारमेव अत्र विचारयन्तः स्मः इति एतावान् विशेषः अद्यतनपाठे भवतु। इतः अग्रे वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे भुहादिप्रकरणस्य अस्य 33 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।